ಓಂಕಾರಃ ಬ್ರಹ್ಮಾಂಡಸೃಷ್ಟೇಃ ನಿನಾದಸ್ಯ ಸಾಕ್ಷಾತ್ಕಾರಃ ವೇದೋಪನಿಷದಾಂ ತಥಾ ಪ್ರಾಚ್ಯ ಸಂಸ್ಕೃತೇಃ ಉದ್ಗ್ರಂಥಾನಾಂ ದೃಷ್ಟಿಕೋನಸ್ಯ ಏಕಂ ವಿಶ್ಲೇಷಣಂ ಅಸ್ಯ ವಿಷಯಸ್ಯ ಪರಿಕಲ್ಪನಾಂ ಪ್ರಸ್ತುತಿಂ ವೇದಪಠನಂಚ ಕರೋತಿ ಶ್ರೀ ಸಿ ವಿ ಗೋಪಿನಾಥಃ. ಯಂ ಶ್ರವಣಧ್ವನಿಃ ಕರ್ನಾಟಕರಾಜ್ಯಸ್ಯ ಮೈಸೂರುಮಂಡಲಸ್ಯ ರಾಧಿಕಾ ಪ್ರೊಡಕ್ಷನ್ಸ್ ದ್ವಾರಾ ನಿರ್ಮಿತ. ತಥಾ ಅಸ್ಯಾಹ ಧ್ವನಿಮುದ್ರಣಂ ಆರ್ ಕೆ ಕ್ರಿಯೇಟರ್ಸ್ ಇತ್ಯೇಷಾಂ ಮೈಸೂರುನಗರಸ್ಥ ಧ್ವನಿಮುದ್ರಣಾಲಯೇ ಕೃತಂ. ಅಸ್ಯಾಹ ಧ್ವನಿಮುದ್ರಿಕಾಯಾಹ ನಿರ್ಮಾಣೆ ಪ್ರೋತ್ಸಾಹಂ ಸಹಕಾರಂಚ ದತ್ತವತ್ಯೈ ರಾಜಸ್ಥಾನರಾಜ್ಯಸ್ಯ ಸೀಕರ್ ಮಂಡಲಸ್ಯ ಲಕ್ಷ್ಮಣಗಢಸ್ಯ ಮೋದಿ ಇನ್ಸ್ಟಿಟ್ಯೂಟ್ ಆಫ್ ಟೆಕ್ನಾಲಜಿ ಆ್ಯಂಡ್ ಸೈನ್ಸ್ ಸಂಸ್ಥಾಯೈ ಅಸ್ಮಾಕಂ ಧನ್ಯವಾದಾः. ಅಸ್ಯಾಹ ಧ್ವನಿಮುದ್ರಿಕಾಯಾಹ ಪ್ರತಿಕೃತಿಕರಣಂ ಸಾರ್ವಜನಿಕರೀತ್ಯಾ ಪ್ರಸಾರಣಂಚ ನಿಷಿದ್ಧಂ. ಅಸ್ಯಾಹ ಸರ್ವಸ್ವಾಮ್ಯಂ ರಾಧಿಕಾ ಪ್ರೊಡಕ್ಷನ್ಸ್ ಸಂಸ್ಥಾಯಾಹ ಸ್ವಾಮಿನ್ಯಾಹ ಶ್ರೀಮತಿ ರಾಧಿಕಾ ಗೋಪಿನಾಥ ಮಹಾಭಾಗಾಯಾಹ ಭವತಿ. ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಓಂ ಶ್ರೀ ಮಹಾಗಣಪತಯೇ ನಮಃ. ಓಂ ಸಹನಾವವತು ಸಹನೌ ಭುನಕ್ತು ಸಹ ವೀರ್ಯಂ ಕರವಾವಹೈ ತೇಜಸ್ವಿನಾವಧೀತಮಸ್ತು ಮಾ ವಿದ್ವಿಷಾವಹೈ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಓಂ ಅಗ್ನಿಶೋಮಗುರುದ್ವಯಂ ಪ್ರಣವಕಂ ಬಿಂದುತ್ರಿನೇತ್ರೋಜ್ವಲಂ ಭಾಸ್ವದ್ರೂಪಮುಖಂ ಶಿವಾಂಗ್ರಿಯುಗಲಂ ಪಾರ್ಶ್ವಸ್ಥಸೂರ್ಯಾನಿಲಂ ಉದ್ಯದ್ಭಾಸ್ಕರಕೋಟಿಕೋಟಿಸದೃಶಂ ಹಂಸಂ ಜಗದ್ವ್ಯಾಪಿನಂ ಶಬ್ದಬ್ರಹ್ಮಮಯಂ ಹೃದಂಬುಜಪದೇ ನೀಡೇ ಸದಾ ಸಂಸ್ಮರೇತ್. ಬ್ರಹ್ಮಾಂಡ ಸೃಷ್ಟೇಃ ನಿನಾದಸ್ಯ ಸಾಕ್ಷಾತ್ಕಾರ ರೂಪಸ್ಯ ಶಬ್ದಬ್ರಹ್ಮಚೇತ್ಯ ಹೂಯಮಾನಸ್ಯ ಓಂಕಾರ ಶಬ್ದಸ್ಯ ವ್ಯಾಖ್ಯಾನಂ ಕ್ಲಿಷ್ಟಕರಂ ಗುರುತರಂಚ. ತಥಾಪಿ ಅಹಮತ್ರ ಓಂ ಶಬ್ದಸ್ಯ ಅಧ್ಯಯನಂ ಪೂರ್ವಸಂಸ್ಕೃತೇಃ ಉದ್ಗ್ರಂಥಾನಾಮಾಧಾರೇಣ ತಸ್ಯ ವಿಶ್ಲೇಷಣಂ ಚ ಕರ್ತುಂ ಅಲ್ಪೀಯಾಂಸಂ ಪ್ರಯತ್ನಂ ಕರಿಷ್ಯೆ. ವೃತ್ಯಾಹಂ ಅಭಿಯಂತಾ. ಅತಃ ವಿಶ್ಲೇಷಣಮಿದಂ ತರ್ಕಸಹಿತಂ ವೈಜ್ಞಾನಿಕಂ ಚ ಭವೇದಿತಿ ಮಮಾಶಯಃ. ಓಂ ಶಬ್ದಃ ಸೃಷ್ಟೇಃ ಆದಿಮೋ ನಾದಃ ಅಮುಂ ಶಬ್ದಬ್ರಹ್ಮ ಇತ್ಯಾಹ್ವಯಂತಿ. ವಸ್ತುತಃ ಕಷ್ಟಸಾಧ್ಯಂ ಸೃಷ್ಟೇಃ ವಿಸ್ಮಯಕಾರಿ ಘಟನಾವರ್ಣನಂ. ತಥಾಪಿ ವೇದಾನಾಂ ಪುರಾಣಾನಾಂ ಪೂರ್ವಸಂಸ್ಕೃತೇಃ ಉದ್ಗ್ರಂಥಾನಾಂಚ ದೃಶಾ ಸೃಷ್ಟ್ಯಾರಂಭೆ ಉತ್ಪನ್ನಸ್ಯ ಓಂ ಶಬ್ದಸ್ಯ ಲಘುತರಂ ವ್ಯಾಖ್ಯಾನಂ ವಿಧಾತುಂ ಶಕ್ನುಮಃ. ಆಧುನಿಕ ವಿಜ್ಞಾನೆ ಅನಿಲಗೋಲಸ್ಯ ಸ್ಫೋಟಃ ಬಿಗ್ ಬ್ಯಾಂಗ್ ಸಿದ್ಧಾಂತಾಖ್ಯಃ ಅತ್ಯಂತಂ ಪ್ರಥಿತನಾಮ. ಸೃಷ್ಟೇಃ ಆದೌ ಜಾಯಮಾನಸ್ಯಾಸ್ಯ ಸ್ಫೋಟನಸ್ಯ ವಿವರಣಂ ವಿಜ್ಞಾನೇನ ಪ್ರದೀಯತೆ. ವೇದೋಪನಿಷದಾದಿ ಗ್ರಂಥೇಷ್ವಪಿ ಸ್ಫೋಟಸ್ಯಾಸ್ಯ ವಿವರಣಪ್ರದಾಯಕಾಃ ಮಂತ್ರಾಃ ಸಂತಿ. ಹಿರಣ್ಯಗರ್ಭಸೂತ್ರೇ ಹಿರಣ್ಯಗರ್ಭ ಇತ್ಯುಕ್ತೆ ಸುವರ್ಣಾಂಡಂ ತಚ್ಚ ಸ್ಫುಟಿತ್ವಾ ಸರ್ಜನಮಾರಭ್ಯತೆ ಶಬ್ದೇನ ಸಾಕಂ ಪ್ರಕಾಶಃ ಉತ್ಪದ್ಯತೆ ಇತ್ಯುಕ್ತಂ. ಪುರಾಣದೃಷ್ಟ್ಯಾ ಅವಲೋಕನೆ ಕೃತೆ
ಸೃಷ್ಟಿಲಯ ವರ್ತುಲರೂಪೇ ಶಿವತಾಂಡವ ನೃತ್ಯೆ ಡಮರುವಾದ್ಯಾತ್ ನಿಸೃತೋ ನಿನಾದ ಏವ ಓಂ ಶಬ್ದಃ ನೃತ್ತಾವಸಾನೆ ನಟರಾಜರಾಜೋ ನನಾದ ಢಕ್ಕಾಂ ನವಪಂಚವಾರಂ ಉದ್ಧರ್ತು ಕಾಮಃ ಸನಕಾದಿಸಿದ್ಧಾನ್ ಏತದ್ವಿಮರ್ಶೆ ಶಿವಸೂತ್ರಜಾಲಂ. ಶಿವಸ್ಯ ತಾಂಡವ ನೃತ್ಯ ಸಂದರ್ಭೆ ಡಮರೋಹ ನಾದೇನ ಬಹಿರ್ನಿಸೃತಃ ಓಂ ಶಬ್ದಃ. ಸ ಚ ಓಂ ಶಬ್ದಃ ಯಾವಾನ್ ಪ್ರಕರಃ ಆಸೀತ್ ಇತ್ಯುಕ್ತೆ ತಂ ನಿನಾದಂ ನಿಶಮ್ಯ ಬ್ರಹ್ಮಣಃ ಮಾನಸಪುತ್ರಾಃ ಸನಕ ಸನಂದನ ಸನಾತನ ಸನತ್ಕುಮಾರಾಃ ದಿಗ್ಭ್ರಾಂತಾಃ ಸಂತಃ. ಕಸ್ಯಾಃ ದಿಶಃ ಶಬ್ದೋಯಂ ನಿಸೃತಃ ಇತಿ ವಿಸ್ಮಯಮಾನಾಃ ಅತಿಷ್ಠನ್. ತದನು ಕೃತ ವಿಮರ್ಶಾಃ ತೇ ಶಿವಸೂತ್ರಾತ್ ಬಹಿರ್ಭೂತಃ ಶಬ್ದಃ ಸಹ ಇತಿ ಅಜಾನನ್. ಶಬ್ದೋತ್ಪತ್ತಿ ವಿಷಯೇ ತದುಚ್ಚಾರಣ ವಿಷಯೇ ಚ ಯಜುರ್ವೇದ ಸಂಹಿತಾಯಾಃ ವಾಜಸನೇಯ ಸಂಹಿತಾಯಾಂ ತೈತ್ತಿರೀಯೋಪನಿಷದಿ ಶೇಕ್ಷಾವಲ್ಯಾಮಸ್ತಿ ಉಲ್ಲೇಖಃ. ಗುರುಃ ಛಾತ್ರಂ ಪಾಠಂ ಬೋಧಯತಿ. ಪಾಠನ ಸಂದರ್ಭೆ ಗುರುಚ್ಚಾರಣಂ ಅನುಚ್ಚಾರಯತಿ ಶಿಷ್ಯಃ. ಶಿಕ್ಷಾಂ ವ್ಯಾಖ್ಯಾಸ್ಯಾಮಃ ವರ್ಣಸ್ವರಃ ಮಾತ್ರಾಬಲಂ ಸಮಸಂತಾನಃ. ಅಹಮಿದಂ ವಿಸ್ತರೇಣ ಕಥಯಿಷ್ಯಾಮಿ ಇತಿ ಗುರುಃ ಭಣತಿ. ಸಹ ಪೃಚ್ಛತಿ ಶಿಷ್ಯಂ ವರ್ಣಾಃ ಕೆ ಕಾ ಖ ಗಾ ಘ ಇತ್ಯಾದಯಃ. ಸ್ವರಾಃ ಕೆ ಅ ಆ ಉ ಊ ಇತ್ಯಾದಯಃ. ವರ್ಣಸ್ವರಃ ವರ್ಣಾಃ ಸ್ವರೈಃ ಸಹ ಮೇಲನೀಯಾಃ. ತಥಾ ಕೃತೆ ಶಬ್ದಾಃ ಉತ್ಪದ್ಯಂತೆ ಉಚ್ಚಾರಣ ಸೌಕರ್ಯಂ ಭವತಿ. ಕನಿಷ್ಠೋಚ್ಚಾರಣ ಸಮಯಸ್ಯ ಪ್ರಮಾಪಕಃ ಮಾತ್ರಾಕಾಲಃ ಇತ್ಯುಚ್ಯತೆ. ಏಕಮಾತ್ರೋ ಭವೇತ್ ಹ್ರಸ್ವಃ ದ್ವಿಮಾತ್ರೋ ದೀರ್ಘ ಉಚ್ಯತೆ. ತ್ರಿಮಾತ್ರಸ್ತು ಪ್ಲುತೋ ಜ್ಞೇಯಃ ವ್ಯಂಜನಂ ತ್ವರ್ಧಮಾತ್ರಕಂ. ಉದಾಹರಣಾರ್ಥಂ ಅ ಇತ್ಯಕ್ಷರಸ್ಯ ಉಚ್ಚಾರಣಾಯ ಕನಿಷ್ಠಃ ಏಕಕ್ಷಣಾತ್ಮಕಃ ಕಾಲಃ ಸ್ವೀಕ್ರಿಯತೆ. ತಥೈವ ಆ ಇತ್ಯಸ್ಯೋಚ್ಚಾರಣಾಯ ಕ್ಷಣದ್ವಯಂ ಸ್ವೀಕ್ರಿಯತೆ. ವ್ಯಂಜನಸ್ಯೋಚ್ಚಾರಣಂ ಅರ್ಧಮಾತ್ರಾಕಾಲೇನ ಭವತಿ. ಏತಾನಿ ಉಚ್ಚಾರಣಸ್ಯ ಸೂಕ್ಷ್ಮತಮಾನಿ ಪ್ರಮಾಣಾನಿ. ಸೂಕ್ಷ್ಮತಮಂ ಪ್ರಮಾಣಂ ಯದಿ ಸಮತ್ವೇನ ಗೃಹ್ಯತೆ ತದಾ ಡಿಜಿಟಲ್ ನಾಮ್ನಾ ಆಂಗ್ಲಭಾಷಾಯಾಂ ಉಚ್ಯತೆ. ಪ್ಲುತಸ್ವರಸ್ತು ಸೂಕ್ಷ್ಮತಮ ಪ್ರಮಾಣಂ ಅತಿಕ್ರಾಂತಃ. ಯಥಾ ಶಿಶುಃ ರೋದಿತಿ. ಊ ಇತಿ ರೋದನೆ ಸೂಕ್ಷ್ಮತಮಂ ಪ್ರಮಾಣಂ ಉಚ್ಚಾರಣಕಾಲಸ್ಯ ನಾಸ್ತಿ. ತಥೈವ ಸಂಗೀತಮಪಿ ಸೂಕ್ಷ್ಮತಮ ಪ್ರಮಾಣಂ ಅತಿಕ್ರಾಮತಿ. ಸ್ವರಸ್ಯ ವರ್ಣಸ್ಯ ಸೂಕ್ಷ್ಮತಮ ಪ್ರಮಾಣರೂಪಸ್ಯ ಮಾತ್ರಾಕಾಲಸ್ಯ ಚ ಪರಸ್ಪರಂ ಯೋಜನೇನ ಏಕಂ ಸಾಮ ಉತ್ಪದ್ಯತೆ. ಸಾಮ ಇತ್ಯುಕ್ತೆ ನಿರಂತರಃ ಸುಯೋಜಿತಃ ಮಧುರಃ ಶಬ್ದಃ. ಕಿಮತ್ರ ಪರಿಗೃಹ್ಯತೆ? ಸಮಪ್ರಮಾಣಸ್ಯ ಅಂಶಸ್ಯ ಮಾತ್ರಾಕಾಲಃ ಇತಿ ನಾಮ. ಕಿಮತ್ರ ಪರಿತ್ಯಜ್ಯತೆ? ನಿರಂತರಃ ವಿಷಮಃ ಶಬ್ದಃ. ಶಾಂತಿಮಂತ್ರೇಪಿ ಸಹ ಶಬ್ದಾರ್ಥೆ ಸಾಮ ಶಬ್ದಃ ಉಪಯುಜ್ಯತೆ. ತದ್ಯಥಾ ಸ ಮಾ ಶಾಂತಿಃ. ಇಸ್ಲಾಂ ಧರ್ಮಸ್ಯ ಸೂಫಿ ಪದ್ಧತಾವಪಿ ಸಹ ಸಮಶಬ್ದೌ ಪ್ರಯುಜ್ಯೇತೆ. ಲಾ ಇಲಾಹಿ ಇಲ್ಲಲ್ಲಾ. ಯಹ ಶಬ್ದಃ ಕಂಚನ ವ್ಯಕ್ತಿ ವಿಶೇಷಂ ಅಲ್ಲೇನ ಸಹ ಸಂಯುನಕ್ತಿ ಸ ಶಬ್ದಃ ಸಮ ಇತ್ಯಾಖ್ಯಾಯತೆ. ಶಬ್ದಸ್ಯ ಉಚ್ಚಾರಣಮತ್ರ ಪರಿಗಣ್ಯತೆ. ವೇದಾಃ ಅಪಿ ಸಸ್ವರಾಃ ಇತ್ಯುಚ್ಯಂತೆ. ಚತುರ್ಷು ಸ್ತರೇಷು ವಯಮೇತಾನ್ ಸ್ವರಾನ್ ಪ್ರಯುಣ್ಮಹೆ. ಉದಾತ್ತಃ ಸಾಧಾರಣ ಶಬ್ದಸ್ತರಃ. ಅನುದಾತ್ತಃ ಸಾಧಾರಣ ಸ್ತರಾತ್ ಕನೀಯಾನ್ ಸ್ತರಃ.
स्वरितः साधारणस्तरात् उच्चः शब्दः प्रचयः असाधारणः इति। उदात्त अनुदात्ताभ्याम् अन्यः उच्चः दीर्घीकृतः शब्दः प्रचयः इत्युच्यते। स्वरा इव इस्लाम् धर्मेऽपि पवित्र कुरान् पाठस्य व्याकरणं विद्यते। शब्दानाम् उच्चनीचोच्चारणस्य नियन्त्रयित्री तौज़ीर् नाम्नी पद्धतिरप्यस्ति तत्र। क्रिस्तधर्मस्य ग्रिगोरियन् पठनेऽपि टेप् मेथड् नामकः उच्चारणविषयः विद्यते। वेदानां स्वरपद्धतावपि वेदानुसारेण स्वरे पार्थक्यं विद्यते। ऋग्वेदे 4, यजुर्वेदे 4, सामवेदे 7, अथर्ववेदे 8 च स्वराः सन्ति। एवं स्वरव्यञ्जनमात्राबलैः सह सूक्ष्मतमोच्चारणकालस्य योजनेन उत्पद्यते शब्दः। स्वरभागे मया स्वरस्य स्तरः प्रोक्तः। उदाहरणार्थं ऋग्वेदे एकस्मिन् मन्त्रे अ इत्यक्षरम् अनुदात्तं चेत् मी इत्यस्य प्रचयो भवति। अग्निमीळे पुरोहितम्। अत्र अ इत्ययं वर्णः अनुदात्तः, मि इत्ययं प्रचयः। यतः अयं विस्तीर्य मी इत्युच्चार्यते। मन्त्रा एव अमीवर्णाः ऋग्वेदस्य। कोऽयं मन्त्रो नाम? मननात् मन्त्रः अथवा मनः त्रायते इति मन्त्रः। मनस्त्रायते इत्यस्य चित्तं रक्षति इत्यर्थः। अतः यः मनः रक्षति स मन्त्रः। क्षतात् त्रायते इति क्षत्रियः। न्याय्ये पथि उत्पद्यमानान् आघातान् यो निवारयति सः क्षत्रियः। मनस्त्रायते इति मन्त्रः। मनसः आघातान् यो निवारयति स मन्त्रः। संस्कृतेः शब्द अनेकार्थाः, अतः मन्त्रशब्दोऽपि बह्वर्थः। मनः इत्युक्ते चित्तं, त्रः इत्युक्ते मुक्तिदायिका क्रिया। मनो हि प्रापञ्चिकवस्तुविशेषैः आवृतं वर्तते। मन्त्रः तदावरणं नाशयति। अथवा मन्त्राः अचिन्त्याः, अलौकिकाः, ज्ञानगम्याः, अनुभवातीताः, कम्पनरूपाः। एतानि कम्पनानि प्रापञ्चिकनिश्चितस्थितेः मनः बहिर्नेतुं शक्तानि। के पुनरिमान् मन्त्रान् असृजन्? के वदन्? सिद्धाः महर्षयः स्वतपौबलेन इमान् मन्त्रान् साक्षात्कृतवन्तः। तपसा प्राप्तान् अमून् आध्यात्मिकशक्तेः ज्ञानस्य च मूलाङ्कुरान् सततं शिष्यान् अबोधयन्। तादृशः कश्चन मन्त्रः इदं जगत् नामरूपम् इति। विश्वस्थितेः साक्षात्कारः कः? अर्थात् वयं प्रपञ्चे किं पश्यामः? वृक्षान् पश्यामः, सस्यानि पश्यामः, चन्द्रमसं पश्यामः, सूर्यं पश्यामः, मनुष्यांश्च पश्यामः। सर्वे एते आकृतिमन्तः। स च वस्तुरूपः आकारः मनसि स्थितः। तस्य आकारस्यापि अस्ति शब्दः कश्चन, तस्य नाम इत्याह्वानम्। अतएव जगदिदं नामरूपम्। अतः विश्वस्य निश्चितं रूपं नाम्नि साक्षात्कृतम्। मनुष्यस्य लघुतमम् अंडांशं गृहीत्वा चित्तवृत्तिरुत्पद्यते। केयं चित्तवृत्तिः? मनसि चिन्तनतरङ्गाः सततम् उत्पद्यमानाः भवन्ति। सततचिन्तनजननाय नामरूपं च अपेक्षिते।
भाण्डे जलं संस्थाप्य पाषाणे क्षिप्ते तरङ्गाः उत्पद्यन्ते ते च निरन्तरं तिष्ठेयुः नलिकायाः बिन्दुरूपेण पतत् जलं निरन्तरं यथा तरङ्गान् जनयति तथा चित्तवृत्तौ सत्यां मनसि चिन्तनतरङ्गाः सततं जायन्ते नामरूपे अपेक्षन्ते अमी तरङ्गाः मनसि सदा भौतिकविषयचर्वणं भवेत् कार्यानेन प्रयाणीयम् इति चिन्तयामः कार्यानमिति शब्दे श्रुते कार्यानस्य रूपं पुरतः समायाति यदा लड्डू इति शब्दः श्रूयते तदा मनः पञ्चेन्द्रियैः तस्य आस्वादनमेव चिन्तयति एवं शब्दः तदर्थगतवस्तुचिन्तनं चेति कार्यद्वयं चेतसि सततं जायते अणुप्रमाणात् महत्प्रमाणपर्यन्तं चित्तवृत्तीनां क्रिया प्रचलन्ती वर्तते यथा एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् मुष्टिप्रमितायां मृत्तिकायां ये गुणाः भवन्ति ते एव गुणाः तन्मृत्तिकायुतभूमौ भवन्ति तथैव मनुष्यस्य अण्डांशस्य ज्ञानम् अस्मान् ब्रह्माण्डज्ञानं प्रति नेष्यति नामरूपं जगत् इत्यस्मिन् वाक्ये रूपं बाह्यस्वरूपं वृक्षाणां त्वगिव नाम इतीदम् आभ्यन्तरं सत्वं शरीरं रूपमुत स्वरूपं मन एव अन्तःकरणं नाम वा वाक्शक्तिप्रदायिनः विश्वव्यापिनः इमे शब्दाः नामरूपाभ्यां युक्ताः चित्तसाक्षात्कारः शब्दरूपेण बहिः निस्सरति चित्तवृत्तिरपि नामरूपाभ्यां युता एवमेव सृष्टिकर्ता ब्रह्म स्वचित्तवृत्तिद्वारा मानवसर्जनम् आरभते सा मनोद्वारा संपन्ना पूर्णसृष्टिः हिरण्यगर्भसूक्ते वयमिदं द्रक्ष्यामः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् हिरण्यगर्भस्य स्फोटनेन प्रकाशेन सह शब्दः उत्पन्नः शब्दोत्पत्तिरेव शब्दसाक्षात्कारः उत्पन्नोऽयं शब्दः सृष्टेः आदिमः शब्दः अत एव ओङ्कारः शब्दब्रह्मेति उच्यते ओम् इत्ययं सृष्टेः प्रथमः शब्दः दृग्गोचरं यत् विश्वस्य स्वरूपं तत् अभिव्यक्तरूपम् अस्य पृष्ठतः अनभिव्यक्तः स्फोटः शब्दसाक्षात्कारः क्रिस्तधर्मेति क्रिस्तेः आदिमशब्दस्य कल्पना वर्तते सैण्ट् जान् साधोः जान् महोदयस्य क्रिस्तदेवस्य वेदवाक्ये सृष्टेः आद्यस्य शब्दस्य उल्लेखो विद्यते विषयममुम् आदौ शब्दः भगवता सह आसीत् तदनु शब्द एव भगवान् सम्पन्नः इति साधवः जान् महाभागाः अवर्णयन् एषः निरन्तरस्फोटः सर्वेषामभिप्रायाणां नामरूपाणां च वस्तुभूतो वर्तते एतया शक्त्या सृजन् भगवान् स्फोटरूपेण काञ्चन स्थितिं प्राप्य इन्द्रियग्राह्यविश्वरूपेण बहिः प्रकाशते ओम् इत्यनेनैव स्फोटः साध्यः अतः अभिन्नौ ओङ्कारस्फोटौ यथा शब्दार्थौ पृथक् कर्तुम् अशक्यौ तथैव विश्वसाक्षात्कारस्फोटरूपोङ्कारौ च पृथक् कर्तुम् अशक्यौ तस्मात् ओङ्कारः शब्दानां मध्ये पवित्रतमः सर्वनामरूपवस्तूनां मातृभूतः अयम् ओङ्कारः ब्रह्माण्डस्य साक्षात्काररूपः सर्वाधारः अखण्डश्च
शब्दब्रह्मरूपेण सृष्टेः आदिमः शब्दः, नादब्रह्मरूपेण सङ्गीतस्य मूलस्रोतः। उपनिषदां दृशा इमान् अंशान् अवलोकितुं पारयामः। यथा महानारायणोपनिषदि अकार उकार मकार इति तान् एकदा समभरत् तदेतदोमिति। अकारोकार मकारैः ओङ्कारः उद्भूतः इति कथ्यते। एतेषु वर्णेषु अकारः आदिग्रन्थिः, उकारः मध्यग्रन्थिः, मकारः अन्त्यग्रन्थिः इति ज्ञानविदः व्यवहरन्ति। तथैव अकारोकारमकारान् ब्रह्मविष्णुमहेश्वरैः सह तोलयन्ति। ओङ्कारे सन्ति त्रयो देवाः। मया पूर्वोक्तरीत्या स्वरव्यञ्जनयोर्मेलनेन शब्दः उत्पद्यते। समयस्य लघुतम प्रमाणमेव तत्र हेतुः। सर्वेषु शब्देषु स्वराः व्यञ्जनानि मात्राधारश्च भवन्ति। महानारायणोपनिषदाधारेण अ तथा उ इत्येतत् स्वराक्षरद्वयं, मु इतीदं व्यञ्जनम्। ओङ्कारस्य संयोजनं क्रमव्यत्यासं च यदि पश्यामः तर्हि सर्वशब्देभ्यः भिन्नं संयोजनम् अत्र दृश्यते। एवम् ओङ्कारे सन्ति बहूनि संयोजनानि। छान्दोग्योपनिषदि विवेचनशक्तेः आत्मसाक्षिणः उल्लेखोऽस्ति। ओमित्येकाक्षरं ब्रह्म अग्निर्देवता ब्रह्म इत्यार्षं गायत्री छन्दः परमात्मा स्वरूपम्। ओङ्कारे ब्रह्मा प्रच्छन्नो भूत्वा स्थितः। ब्रह्मपदेन आत्मसाक्षि विवेचनाशक्त्योश्च परमार्थो गृह्यते। तन्नाम ओङ्कारे निहितं सर्वम्। केचन ओङ्कारं गायत्रीमन्त्रेण सह उपमान्ति। ओङ्कारस्य अकारोकारमकाराख्यान् त्रीन् भागान् गायत्रीमन्त्रस्य त्रिभिर्भागैः सह तोलयन्ति। माण्डूक्योपनिषदि ओङ्कारः कालातीतः इत्युक्तम्। ओमित्येदक्षरमिदगं सर्वं तस्योपव्याख्यानं भूतं भवद्भविष्यदिति सर्वं ओङ्कार एव। यच्चान्यत्रिकालातीतं तदप्योङ्कार एव। भूतभविष्यद् वर्तमानकालाः ओङ्कारे निहिताः। अतः ओङ्कारः कालातीतः। मण्डूकस्य भावः माण्डूक्यः। मण्डूक इत्युक्ते भेकः। मण्डूक इव उपविश्य मनसः स्थिरीकरणं कुर्यात्। इयं माण्डूक्योपनिषत् ओङ्कारविषये तस्य ध्यानविषये च ज्ञानं प्रददाति। मुण्डकोपनिषदि ओङ्कारः प्रणव इत्याहूतः। प्र इत्युपसर्गः, नव इत्यस्य नूतनमित्यर्थः। अतः प्रणव इत्युक्ते नित्यं, नूतनं, निरन्तरञ्च इत्यादयोऽर्थाः सम्भवन्ति। प्रणवो धनुःशरो ह्यात्मा ब्रह्मतल्लक्ष्यमुच्यते। अप्रमत्तेन वेद्धव्यं शरवत्तन्मयो भवेत्। मुण्डके ओङ्कारः धनुषा उपमितः। अस्माकं लक्ष्यं ब्रह्मज्ञानप्रापणम् उत आत्मसाक्षिविवेचनाशक्त्योश्च प्रापणम्। लक्ष्यं प्रति बाणः विमोक्तव्यः। बाणः धनुः अवलम्बते। धनुरेव बाणस्याधिकरणम्। ब्रह्मज्ञानरूपलक्ष्यप्राप्त्यर्थम् ओङ्काररूपिधनुः अपेक्षितम्। प्रणवरूपधनुषा ब्रह्मज्ञानरूपं विवेचनाशक्तिसहितं च लक्ष्यम् आत्मरूपबाणमुपयुज्य भेदनीयम्। तथा भेदे कृते जीवात्मा परमात्मनि लीयते। मुण्डके
ಅಪ್ರಮತ್ತೇನ ಇತ್ಯಯಂ ಶಬ್ದಃ ಪ್ರಯುಕ್ತಃ. ಪ್ರಮತ್ತಃ ಅಪ್ರಾಪ್ತಲಕ್ಷ್ಯಃ. ಅಪ್ರಮತ್ತಃ ಲಕ್ಷ್ಯಪ್ರಾಪ್ತಿಯೋಗ್ಯಃ. ಅತಃ ಯಥಾ ಧನುರೇವ ಬಾಣಸ್ಯ ವೇಗಂ ವರ್ಧಯತಿ ತಥೈವ ಓಂಕಾರಃ ಆತ್ಮರೂಪ ಬಾಣಸ್ಯ ವೇಗಂ ವರ್ಧಯತಿ. ಅತಃ ಆತ್ಮರೂಪ ಬಾಣಯುತೇನ ಧನುಷಾ ಓಂಕಾರರೂಪೇಣ ಲಕ್ಷ್ಯಂ ಅವಶ್ಯಂ ಪ್ರಾಪ್ತವ್ಯಂ. ಕಠೋಪನಿಷದಿ ಅಪಿ ಯಮನಚಿಕೇತಸೋಃ ಸಂವಾದೆ ಓಂಕಾರ ಚರ್ಚಾ ವರ್ತತೆ. ಕಠೋಪನಿಷದಃ ನಾಯಕಃ ಬಾಲಕಃ ನಚಿಕೇತಾಃ ಸಹ ಆತ್ಮಜ್ಞಾನಾಪೇಕ್ಷೆಯ ಯಮಸಮೀಪಂ ಗತ್ವಾ ತೇನ ಸಾಕಂ ಸಂಭಾಷತೆ. ತದಾ ಮಧ್ಯೆ ಸಂವಾದಂ ಓಂಕಾರ ಚರ್ಚಾ ಸಮಾಯಾತಿ. ಸರ್ವೇ ವೇದ ಯತ್ಪದಮಾಮನಂತಿ ತಪಾಂಸಿ ಸರ್ವಾಣಿ ಚ ಯದ್ವದಂತಿ ಯದಿಚ್ಛಂತೋ ಬ್ರಹ್ಮಚರ್ಯಂ ಚರಂತಿ ತತ್ತೇ ಪದಂ ಸಂಗ್ರಹೇಣ ಬ್ರವೀಮಿ ಓಂ ಇತ್ಯೇತತ್. ಯಮಧರ್ಮರಾಜಃ ಸಮಾಸೇನ ಜೀವನ ರಹಸ್ಯಂ ನಿಗದತಿ. ಯಸ್ಯ ವೇದತತ್ವಸ್ಯ ತಪಸಃ ಬ್ರಹ್ಮಚರ್ಯಸ್ಯ ಚ ಪರಿಪಾಲನಂ ವಯಂ ಕುರ್ಮಹೆ ತಸ್ಯ ಸಾರಾಂಶಃ ಓಂಕಾರಃ. ಓಂಕಾರಃ ಲಕ್ಷ್ಯಃ ಅಪಿ. ಪುನಃ ಕಿಂ ಪರಮೋತ್ಕೃಷ್ಟಂ ಇತಿ ಕಥಯನ್. ಏತದ್ಧ್ಯೇವಾಕ್ಷರಂ ಬ್ರಹ್ಮ ಏತದ್ಧ್ಯೇವಾಕ್ಷರಂ ಪರಂ ಏತದ್ಧ್ಯೇವಾಕ್ಷರಂ ಜ್ಞಾತ್ವಾ ಯೋ ಯದಿಚ್ಛತಿ ತಸ್ಯ ತತ್. ಓಂಕಾರಃ ಸರ್ವೇಭ್ಯಃ ಅಕ್ಷರೇಭ್ಯಃ ಪರಮಃ ಸಹ ಬ್ರಹ್ಮಾಪಿ. ಓಂಕಾರಾರ್ಥ ತತ್ವಜ್ಞಃ ಸರ್ವಂ ವಾಂಛಿತಾರ್ಥಂ ಲಭತೆ. ವಿಷಯಮಮುಂ ಯಮೋ ನಚಿಕೇತಸಂ ವದತಿ. ಏತದಾಲಂಬನಂ ಶ್ರೇಷ್ಠಂ ಏತದಾಲಂಬನಂ ಪರಂ ಏತದಾಲಂಬನಂ ಜ್ಞಾತ್ವಾ ಬ್ರಹ್ಮಲೋಕೆ ಮಹೀಯತೆ. ಓಂ ಇತ್ಯೇಷಃ ಶಬ್ದಃ ಸರ್ವಾಧಾರಃ ಸರ್ವೋನ್ನತ ಸಂಕೇತಶ್ಚ. ಓಂಕಾರಾರ್ಥವೇತ್ತ ಬ್ರಹ್ಮಣ್ಯೇವ ರಮತೆ ಇತಿ ಪುನಃ ಪುನಃ ಕಥಯತಿ ಯಮಃ. ತಥೈವ ತಸ್ಯ ಸರ್ವಾಃ ಆಕಾಂಕ್ಷಾಃ ಅಪಿ ಪರಿಪೂರ್ಯಂತೆ. ಋಗ್ವೇದಸ್ಯ ವಾಮದೇವ್ಯ ಮಂತ್ರಾಃ ನಿತಾಂತಂ ಪ್ರಸಿದ್ಧಾಃ. ಓಂಕಾರ ಸಂಕೇತಂ ಪರಾಪ್ರಣವ ಶಬ್ದೇನ ವ್ಯವಹರಂತಿ. ಓಂಕಾರಂ ಸಮುದ್ರಃ ಅಪರಿಮಿತಃ ರೂಪರಹಿತಃ ಸರ್ವವ್ಯಾಪಿ ಚೇತ್ಯಾದಿ ಶಬ್ದೈಃ ವರ್ಣಯಂತಿ. ಸಮುದ್ರೇನ ಸಹ ಓಂಕಾರಸ್ಯ ತುಲನಾ ಕೃತಾ. ಸಮುದ್ರೇ ದೂರಾತ್ ಉತ್ಪದ್ಯಮಾನಾಃ ತರಂಗಾ ಇವ ಸೃಷ್ಟಿಲಯ ರೂಪತರಂಗಾಃ ಓಂಕಾರೇ ವರ್ತಂತೆ. ಅಮೃತತುಲ್ಯಃ ಸಮುದ್ರಃ ಅತಃ ತರಂಗಾಃ ಅಮೃತಸಮಾನಾಃ. ಸಮುದ್ರಾತ್ ಊರ್ಮಿರ್ಮಧುಮಾಂಗ್ ಉದಾರತ್ ಉಪಾಂಶುನಾ ಸಮ ಅಮೃತತ್ವಂ ಆನಠ. ಏವಂ ವಾಮದೇವ್ಯ ಮಂತ್ರಾಃ ಓಂಕಾರಂ ಸಮುದ್ರೇಣ ತೋಲಯಂತಿ. ಶ್ವೇತಾಶ್ವತರೋಪನಿಷದಿ ಓಂಕಾರ ವರ್ಣನ ಸಂದರ್ಭೆ ಕಶ್ಚನ ಸುಂದರಃ ಸಂದರ್ಭೋ ವರ್ಣಿತಃ. ಯಜ್ಞಯಾಗಾದಿಷು ಅಗ್ನಿಕಾರ್ಯಂ ಸಂಪಾದನೀಯಂ. ತದರ್ಥಂ ಅಗ್ನಿಃ ಜ್ವಲನೀಯಃ. ಅರಣಿಂ ಉಪಯುಜ್ಯ ಅಗ್ನಿಃ ಸಮುತ್ಪಾದ್ಯತೆ. ಅಗ್ನಿಮಥನ ಕಾಷ್ಟಂ ಏವ ಅರಣಿಃ. ದ್ವಯೋಃ ಕಾಷ್ಟಯೋಃ ಪರಸ್ಪರಂ ಸಂಘರ್ಷಣೇನ ಅಗ್ನಿಕಣಾಃ ಸಮುತ್ಪದ್ಯಂತೆ. ಇಮಾಂ ಘರ್ಷಣ ಕ್ರಿಯಾಂ ಧ್ಯಾನಸ್ಯ ಸಂಕೇತ ರೂಪಾಂ ಗದಂತಿ. ಮನುಜಸ್ಯ ಶರೀರಮೇಕಃ ಕಾಷ್ಟದಂಡಃ ಓಂಕಾರಶ್ಚ ಅಪರಃ ದಂಡಃ. ಆತ್ಮಾನಂ ಅರಣಿಂ ಕೃತ್ವಾ ಪ್ರಣವಂ ಚೋತ್ತರಾರಣಿಂ. ಧ್ಯಾನ ನಿರ್ಮಥನಾಭ್ಯಾಸಾತ್ ದೇವಂ ಪಶ್ಯೇನ್ನಿಗೂಢವತ್. ಮನುಜ ಶರೀರಮೇಕಃ ಅರಣಿದಂಡಃ. ಓಂಕಾರಃ ಅಗ್ನಿಜನಕಃ ಅಪರಃ ಅರಣಿದಂಡಃ. ಸ ಅಗ್ನಿಜನನ ಕ್ರಿಯಾಂ ಸೂಚಯತಿ. ಗೋಪಥ ಬ್ರಾಹ್ಮಣೆ
एतस्मात् भिन्नः आयामः सूचितः स च सर्वस्मात् भिन्नः। आत्मभैषज्यम् आत्मकैवल्यम् ओङ्कारः। ओङ्कारः भवसागरस्य द्वन्द्वसङ्घर्षान् परिहरति। कस्याश्चित् कुल्यायाः एकस्मात् पारात् अपरं पारं गन्तुं दण्डः कश्चन अपेक्षितः। तथैव भवास्तित्वक्लेशान् अपनोदयितुं प्रणवः वेत्रदण्ड इव भवति। अमृतं वै प्रणवः अमृतेनैव तन्मृत्युं तरति। तद्यथा मन्त्रेण वागर्थं संक्रमेत एवं तत् प्रणवेनापसन्तनोति। अतः प्रणवः अस्माकम् अस्तित्वक्लेशान् निवारयितुं साधनं भवति। प्रश्नोपनिषदि ओङ्कारः अविनाशी निर्विकल्प इति च वर्णितः। तैत्तरीये तु ओङ्कारः शक्तेः प्रभुत्वस्य बलस्य भावोद्वेगस्य च प्रतीकरूपेण कथितः। यश्छन्दसां वृषभो विश्वरूपः। वृषभशब्दस्य बहवः अर्थाः यजुर्वेदे निगदिताः। तत्र वृषभः बलप्रभुत्वशक्तीनां संकेतरूपः। ओङ्कारः वृषभसदृश इति वर्णितः। यः छन्दसां वृषभः इति मन्त्रे ओङ्कारः छन्दसाम् अर्थात् वेदानां ऋषभः तन्नाम नायकः इति वर्णितम्। पातञ्जले योगसूत्रे ईश्वरप्रणिधानसन्दर्भे ओङ्कारः प्रयुक्तः। भक्तिपूर्वकं देवसामीप्यप्रापणमेव ईश्वरप्रणिधानम्। योगः चित्तवृत्तिनिरोधः। चित्तस्य चञ्चलस्य निरोधो योगः। चञ्चरीकं मनो यदा निरुध्यते तदा योगः सिद्ध्यति। पूर्वाग्रहेण चित्तभ्रान्त्या च रहिताः जनाः यदा मनः ओङ्कारसाह्येन एकत्र केन्द्रीकुर्वन्ति तदा सर्वान्तर्दुःखं संघर्षाश्च नश्यन्ति। एतं विषयं बोधयति पातञ्जलं योगसूत्रम्। क्लेशकर्म विपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः। क्लेशकर्मनाशस्य आत्मसंयमस्य ध्यानप्रक्रियाश्च प्रभुप्राप्तिमार्गा इति योगग्रन्थो ब्रूते। गीतायां तु अक्षराणाम् अकारोऽस्मि। अक्षराणां प्रथमः ओङ्कार इत्यंशः वर्णितः। सत्यस्य शब्दस्य भौतिकाभिव्यक्तिरेव प्रपञ्चः। ब्रह्माण्डे विद्यमानशब्दानां समष्टिरूपः ओङ्कारः। ओं शब्दः अकारोकारमकाराणां संयोगेन निष्पन्नः। तत्र आद्यः अकारः ब्रह्मनिभः। अक्षराणाम् अकारोऽस्मि इत्यस्य भगवद्वाक्यस्य अहं ओङ्कारस्य अभिव्यञ्जकः इत्येवम् अर्थः। ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः। ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा। भगवद्गीतायाः सप्तदशाध्यायस्य कश्चन श्लोकः ॐ तत्सत् इति ब्रह्मणः तिस्रः पदवीः घोषयति। ब्राह्मणवेदयज्ञानाम् आयामः ओङ्कार इत्यप्यस्ति। इतः परं पूर्वसंस्कृतेः कतिपयग्रन्थेषु ओङ्कारः कथं वर्णित इति किञ्चित् अवलोकामहे। बौद्धधर्मस्य महायानपद्धतौ प्रसिद्धः वज्रजपः भवति। ॐ मणिपद्मे हुम् इति। ओङ्कारेण अर्थात् उच्छ्वासेन मन्त्रोऽयम् आरभ्यते। श्वासस्तम्भे सति अयम् आह् इति परिवर्तते। निश्वाससन्दर्भे
हुम् इति रूपान्तरं प्राप्नोति। ओङ्कारस्य कण्ठस्थानम् अर्थात् विशुद्धचक्रस्थानम्। आह् इत्यस्य मणिपूरचक्रयुतनाभिस्थानम्। हुम् इत्यस्य हृदयस्थानम् अर्थात् अनाहतचक्रस्थानम् इति बुधाः विश्लेषयन्ति। ओम् इत्येतत् रक्तवर्णीयम्, आह् इत्येतत् पीतम्, हुम् इत्येतत् नीलमिश्रितकपिशवर्णम् इत्यपि परिगणयन्ति। ओम् मणिपद्मे हुम् इत्यस्य वज्रजपस्य तुलना कायवाङ्मानसैः सह कृता विद्यते। कायस्य अस्तित्वं, वाचः अभिव्यक्तत्वं, मनसः चित्तप्रज्ञात्वञ्च अर्थः। एतैः त्रिभिरंशैः ओम् आह् हुम् इत्येतत् त्रयम् अभिव्यज्यते। जैनमते नमोकारमन्त्रः पवित्रतमः। मङ्गलेषु आदिमङ्गलस्य उत निबद्धमङ्गलस्य मन्त्रः। एषो पञ्चनमोक्कारो सर्वपापप्रणाशनो मङ्गलानाञ्च सव्येसिं फडमं होयि मङ्गलम्। ओङ्कारः आदिमङ्गलः उत निबद्धमङ्गलः। अयं नमोकारमन्त्रः सर्वपापनाशकः। नित्यपूजायामयं प्रयुज्यते। मङ्गलानामादिः मङ्गलः ओङ्कारः। अयं सृष्टेः आदिमो मङ्गलः। ॐ नमो अरिहन्ताणाम्, ॐ नमो सिद्धाणाम्, ॐ नमो आयिर्याणाम्, ॐ नमो वोज्ञायाणाम्, ॐ नमो लोयसव्वसाहूणाम्। पञ्चनमोकारमन्त्राः अरिहन्ताणाम् अरिहन्त्रे, सिद्धाणाम् सिद्धेभ्यः, आयिर्याणाम् आचार्येभ्यः, वोज्ञायाणाम् उपाध्यायेभ्यः, लोयसव्वसाधूनाम् सर्वसाधुभ्यश्च प्रणामकथनस्य मन्त्राः। एते मन्त्राः ओङ्कारेण आरभ्यन्ते। आदिमङ्गलस्य श्रेष्ठस्य नमोकारमन्त्रस्य अज्ञानी न कोऽपि जैनः अस्ति। दिगम्बराः, श्वेताम्बराः, स्थानकाः सर्वेपि मन्त्रममुम् अनुसरन्ति। धवलटीका ग्रन्थे खण्डागमसूत्रे च मन्त्रस्यास्य चर्चा वर्तते। महानारायणोपनिषदि वर्णितम् ओङ्कारस्य अकारोकारमकार संयोजनमत्र जैनमते उन्नतस्तरं प्राप्तम्। अत्र अ प्लस् अ प्लस् अ प्लस् उ प्लस् मु एवं चतुर्णां स्वराणाम् एकस्य व्यञ्जनस्य च संयोगेन महत्तरं संयोजनम् उद्भवति। अत्र त्रयः अकाराः अरिहन्तृ अशरीर आचार्यान् प्रतिनिदधति। उकारः उपाध्यायं, मकारश्च मुनिं प्रतिनिदद्धः। सिक्खधर्मेऽपि ओङ्कारः प्रशस्तः। इक्योंकार सतनाम कर्ता पुरुष, निर्भौ निर्वैर, अकाल मूरत, अजूनी सैभंग, गुर प्रसाद, जप आदि सच जुगादि सच, है बे सच, नानक होसे भे सच। एक एव देवः, ओङ्कारवाहनेन गम्यः स देवः। परमसत्यः ओङ्कारः सर्वान् वहति। सृष्टिकर्त्रे ओङ्काराय निर्भौ न भयं, निर्वैर न द्वेषः, अकालामूरत् स च कालातीतः, सर्वव्यापी च, अजूनी अयोनिजः, सैभं स्वयं प्रकाशः, गुरुप्रसाद गुरुकृपा प्राप्यश्च। ओङ्कारः सृष्टेरादौ मध्ये अन्त्ये च सत्य एव। वचनमिदं नानकदेवस्य।
इक्योंकार इत्येषः सिक्खधर्मस्य मूलमन्त्र आधारभूतो मन्त्रः। किमर्थम् ओंकारेणैव सर्वे मन्त्राः आरम्भणीयाः? यतः शब्दस्य विश्वस्य च सर्जने आदिमः ओंकारः। ओंकारेणैव मन्त्राः सर्वे प्रारभ्यन्ते। अस्मत्पूर्वजानाम् अस्माकं नाम्ना सहास्ति सम्बन्धः। उदाहरणाय अहमस्मि सीवी गोपीनाथः। अत्र सीवी इत्याभ्यां शब्दाभ्यां मम स्थलं पितृनाम च संयोज्य वदामि। अहं मम पितृपादान् पितामहं च दृष्टवान्। प्रपितामहं नाहम् अवलोकितवान्, परं तस्य नामापि वदामि। एवमेव सर्वशब्दमूलम् ओङ्कारः, सर्वशब्दैः सम्बद्धः। अत एव ॐ गुरुभ्यो नमः, ॐ गणेशाय नमः चेत्यादिरूपेण सर्वे मन्त्राः ओङ्कारेणैव आरभ्यन्ते। प्राचीनपद्धतौ नाम्ना सह वंशकथनं प्रवरनाम्ना उच्यते स्म। भार्गवच्यवन आप्नुवान और्व जामदग्न पंचारुषेय प्रवरान्वितः। श्रीवत्सगोत्रः आपस्तंभसूत्रः यजुशाखाध्यायी गोपीनाथ शर्मा अहंभो अभिवादये। नाहं भार्गव च्यवन आप्नुवान औरव जमदग्निमुनीन् दृष्टवान्, तथापि तेषां नामभिः सह सम्बन्धं परिकल्प्य स्वनाम ब्रवीमि। तथैव सर्वशब्दमूलभूतम् ओङ्कारं सर्ववेदमन्त्राणामादौ प्रयुण्महे। वेदमन्त्रपठनसन्दर्भे आदौ अन्त्ये च हरिः ओम् इति वाक्यं प्रयुण्महे। अत्र हरिशब्दः नानार्थकः। तस्य अश्व, सूर्य, विष्णुवादयो बहवः अर्थाः विद्यन्ते। विष्णुपदस्य प्रसृतः सर्वव्यापी इति वार्तः। हि इति विभक्त्यन्तस्य उच्चारणे शक्तिर्वर्धते। हरिः ओम् इत्यनेन ओङ्कारः सर्वत्र व्याप्तः प्रसृतो वा इत्यर्थो गम्यते। ओङ्कारस्य सर्वव्याप्तत्वस्य दृढीकरणं भवति। अस्य ओङ्कारस्य उच्चारणं कीदृशं भवेत्? नादात् तनुमनिषौ इत्युक्ते ओङ्कारोच्चारणं नाभितः आरभेत। भ्रूणावस्थायां शिशुः मातृगर्भस्थः नाभिनालद्वारैव पोषकांशान् गृह्णाति। तस्मात् ओङ्कारोऽपि नाभौ उत्पद्यते। नाभिहृदयकण्ठरूपा तनुः अकारं, नासिका उकारं, बुद्धिः मकारं च सूचयति। ओङ्कारशब्दसङ्केतः नाभितः आरभ्य कण्ठनासिकयोः प्रविश्य प्रवृद्धः सन् मनसः निर्गच्छेत्। भारतदेशे सर्वसंस्कृतेः अभिवृद्धिस्तरेषु ओङ्कारः उपयुक्तः। देवानां विषये अभिप्रायकथनावसरेऽपि युक्तियुक्ततया ओङ्कारप्रयोजनं स्वीकृतम्। एकदेववादिनः, देवबहुत्ववादिनः, नास्तिकाः सर्वेपि ओं शब्दम् अङ्गीकुर्वन्ति, उपयुञ्जते च। अस्य विश्लेषणस्य उपान्तसमये अमुष्मिन् पुनरेकवारं माण्डुक्योपनिषदः उल्लेखान् पश्यामः। लघ्वी अपि एषा उपनिषद् तात्विकदृष्ट्या महती एव। ओङ्कारः न केवलमविनाशी किन्तु सर्वग्राह्यवस्तुस्वरूप इति उपनिषदियं सूचयति। अथर्वणवेदः माण्डोक्योपनिषदो मूलम्। 12 मन्त्रयुताम् इमाम् उपनिषदं मुक्तिकोपनिषद् इत्यपि कथयन्ति।
मोक्षाकांक्षिभ्यः अर्थात् मुमुक्षुभ्यः माण्डुक्योपनिषत् मार्गं निर्दिशति, मोक्षद्वारं च उद्घाटयति। श्री शंकराचार्य भगवत्पादाः इमां वेदान्तार्थसारसंग्रहः इत्यवर्णयन्। माण्डूक्ये निराकारं निर्गुणं च ब्रह्म नामरूपरीत्या ओङ्काररीत्या वा प्रत्यक्षं भवतीत्युक्तम्। सर्वं ह्येतद्ब्रह्मायमात्मा ब्रह्म सोऽयमात्मा चतुष्पात्। आत्मापि ओङ्कारनिभः स्थूलसूक्ष्मकारणतुर्यरूपाः आत्मनो विभागाः। ओङ्कारस्य अकारोकार मकार मात्ररूपाः एव। मात्रायाः अभावः अमात्रशब्देन उच्यते। आत्मनः एते भौतिकमनोवैज्ञानिककारणतुर्येन्द्रियातीताः चत्वारो भागाः अकारोकार मकार मात्रैः सह उपमिताः। जाग्रत् स्वप्न सुषुप्तात्मशक्तिरूपार्थान् आत्मनः चत्वारो भागाः निर्दिशन्ति। ते च ओङ्कारेण साम्यं भजन्ते। जाग्रत् स्वप्न सुषुप्तीः अकार उकार मकारैः सह तोलयन्ति। तुरीयम् अमात्रेण सह तोलयन्ति। द्वयोः ओङ्कारयोः मध्ये स्थितः शून्यकालः अमात्रः। मम कथनस्य उपसंहारात् पूर्वं श्रीरामकृष्णमार्गस्य अनुयायिनः श्रेष्ठ परिव्राजकस्य पूज्य मुख्यानंद स्वामिनः ओंकार विषयकाभिप्रायम् अहं वक्तुमिच्छामि। ओंकारः सर्वतोमुखः व्यापकः अनात्मीयः पवित्रः परमश्रेष्ठः दिव्यस्थितिद्योतकः सच्चिदानन्दस्वरूपश्च शब्दसंकेतः। अतः भवव्यवहारः पूर्णः ओंकारेण साक्षात् क्रियते। ओम श्री गुरुभ्यो नमः। हरिः ओम।